लिंगं वरुणं प्रपद्ये तीर्थं मे देहि तयञ्चिदः यन्मया भुक्तमासाधूनां पापेभ्यो प्रतिग्रह यन्मे मनसा वाचा कर्मणा वा दुष्कृतं कृतं तन्नो इन्द्रो वर्णो बृहस्पतिः सविता याजपनन्तु पुनः नमो अग्ने सुमते नम इंद्राय नमो वरुणाय नमो वरुण्यै नमो मरुद्भ्यः यदवाक्रोधं यद्वेत्तं यदशान्तं तदव्यगच्छान्तम् अध्यासनो नहते पानाद्यं योग्रायं प्रतिगृहात् तन्नो वरुणो राजा पतिनाद्यमर्षवचलः सोऽहं वापो विरजो निमृक्तो मुक्तविल्किषः नागस्य पृष्ठमारुद्गर्भे ब्रह्मलोकताम् यस्यां वरुणस्य अग्नये पुनाद्युभर्मसळः हरिः ओम्।